हरि ओम श्री गुरुभ्यो नमः। श्री सीतालक्ष्मण भरत शत्रुघ्न हनुमत समेत श्रीरामचंद्र स्वामिने नमो नमः। श्रीमद् वाल्मीकि रामायणं सुंदरकांडं एकोनचत्वारिंश सर्गः। सीता समाश्वासनम्। मणिं दत्त्वा ततः सीता हनुमन्तमथाब्रवीत् अभिज्ञानमभिज्ञातम् एतद् रामस्य तत्त्वतः। मणिं तु दृष्ट्वा रामो वै त्रयाणां संस्मरिष्यति। वीरो जनन्या मम च राज्ञो दशरथस्य च। स ब्रूयस्त्वं समुत्साहे चोदितो हरिसत्तमा। अस्मिन् कार्यसमारम्भे प्रचण्डय यदुत्तरम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। तस्य चिन्तयतो यत्नो दुःखक्षयकरो भवेत्। स तथेति प्रतिज्ञाय मारुतिर्भीमविक्रमः शिरसा वन्द्य वैदेहीं गमनायोपचक्रमे। ज्ञात्वा सम्प्रस्थितं देवी वानरं मारुतात्मजं। बाष्पगद्गदया वाचा मैथिली वाक्यमब्रवीत्। कुशलं हनुमन् ब्रूयाः सहितो रामलक्ष्मणौ सुग्रीवं च सहामात्यं वृद्धान् सर्वांश्च वानरान्। ब्रूयां स्त्वं वानरश्रेष्ठ कुशलं धर्मसहितं। यथा स च महाबाहुर्मां तारयति राघवः। अस्मात् दुःखाम्बुसंरोधात् तं समादतुमर्हसि। जीवन्तीं मां यथा रामः सम्भावयति कीर्तिमान्। तत्तथा हनुमान् वाच्यं वाचा धर्ममवाप्नुहि। नित्यमुत्साहयुक्ताश्च वाचा श्रुत्वा त्वयेरिताः। वर्धिष्यते दाशरथेः पौरुषं मदवाप्ते। मत्सन्देशयुता वाचस्तुता श्रुत्वैव राघवः। पराक्रमविधिं वीरो विधिवत् संविधास्यति। सीतायास्तद्वच श्रुत्वा मारुतिर्हरिसत्तमः शिरश्चञ्चलिमाधाय हनुमान् वाक्यमब्रवीत्। क्षिप्रमेष्यति काकुत्स्थो हर्यक्ष प्रवरैर्वृतः। यस्ते युधि विचित्रारीन् सोऽहं व्यवनयिष्यति। न हि पश्यामि मर्त्येषु न असुरेषु सुरेषु वा। यस्तस्य क्षिपितो बाणां तादुम् उत्सहते घृतः। अप्यर्कमपि पर्जन्यम् अपि वैवस्वतं यमं सहि सोढुं रणे शक्तः तव हेतोर्विशेषतः। सहि सागरपर्यन्तां महीं शासितुमीहते। त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनी। तस्य तद्वचनं श्रुत्वा सम्यक् सत्यं सुभाषितम्। जानकी बहुमेनेधा वचनं चेदमब्रवीत्। ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः। भर्तृस्नेहान्वितं वाक्यं सौहार्दतन्वमानयत्। यदि वा मन्यसे वीरा वसैकाहमरिन्दमः। कस्मिंश्चित् संवृते देशे विश्रान्ताशो गमिष्यसि। मम चेदल्पभाग्यायाः सान्निध्यात् तव वानराम्। अस्य शोकस्य महतो मुहूर्तं मोक्षणं भवेत्। गदेहि हरिशार्दूला पुनरागमनायदो। प्राणानामपि सन्देहो मम चान्यात्र संशयः। तावादर्शनजशोभो भूयो मम परितापयेत्। दुःखादुःखपरामृष्टां दीपयन्निव वानरा। अयं च वीरसन्देहः तिष्ठतीव ममाग्रतः। स्वमुखां स्त्वत्सहायेषु
हर्याक्षेषु हरीश्वरा कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हर्ऋक्षसैन्यानि तौ वा दशरथात्मजो त्रयाणामेव भूतानं सागरस्यास्य लङ्घने शक्तिस्वाद्वैन ते यस्य तव वा मारुतस्य वा एतस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समाधानं त्वं हि कार्यविदम्बरः काममस्य त्वमेवैगः कार्यस्य परिसाधने पर्याप्ता परवीरघ्ना यशस्यन्ते फलोदयः बलै समग्रैर्यदि मां रावणं जित्य संयुगे विजयी स्वपुरीं यायात् तन्मे तस्य यशस्करं सरैस्तु सङ्गुलां कृत्वा लङ्का परबलार्दनः मां नयेत्यति काहुस्तः तत्तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवेदाहव शूरस्य यथा तथा त्वमुपपादयाम् तदर्थोपहितं वाक्यं प्रसृतं धर्मसंहितं निशम्य हनुमान् शेषं वाक्यमुत्तरमब्रवीत् देवी हर्षसैन्यानाम् ईश्वरा प्लवदम्बरः सुग्रीवा सत्त्वसम्पन्नः तवार्ते कृतनिश्चयः स वानरसहस्राणां कोटिभिरभिसंवृतः क्षिप्रमेषति वैदेही राक्षसानां निबर्हणः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनस्सङ्कल्पसम्पन्ना निदेशे हरयस्थिताः येषां नोपरि नाथस्तान् न दिव्याक् सज्जते गतिः न च कर्मसु चीदन्ति महल्स्वमिततेजसः असकृत्यैर्महोत्साही ससागरधराधरा प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तप्रत्यवरः कश्चिन् नास्ति सुग्रीवसन्निधो अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टा प्रेष्यन्ते इतरे जनाः तदनं परितापेन देवी शोको व्यपैतु ते एकोत्पादेन ते लङ्कां एषन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्या विबोधितो तत्सकाशं महासत्त्वो नृसिंहावगमिष्यतः तौ हि वीरो नरवरो सहितो रामलक्ष्मणो आगम्य नगरीं लङ्कां सायकैर्विधमिष्यतां सगणं रावणं हत्वा राघवो रघुनन्दनः त्वामादाय वरारोहे स्वां पुरीं प्रतियासुतीं तदा शशिः भद्रं दे भवा त्वं कालकाङ्क्षिणी अचिरात् रक्ष्यस्य मे रामं प्रज्वलन्तमिवानलं निहते राक्षसेन्द्रेऽस्मिन् सपुत्रम् पुत्रामात्यबान्धवे त्वं समेष्यसि रामेण शशाङ्केनैव रोहिणी क्षिप्रं त्वं देवि शोकस्य पारं याससि मैथिली रावणं चैव रामेण निहतं द्रक्ष्यसे चिरात् एवमाश्वास वैदेहीं हनुमान् मारुतात्मजः गमनाय मदिं कृत्वा वैदेहीं पुनरब्रवीत् तमरिग्नं कृतात्मानं क्षिप्रं द्रक्ष्यसि राघवम् लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितं नखदंशायुधान् वीरान् सिंहचार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं रक्षसि संगतान् शैलाम्बुदनिकाशानां
दङ्गामलयसानुषो नर्ददां कविमुख्यानाम् आर्ये योधान्यनेकशः सदु मर्मणि घोरेण ताडिलो मन्मथेषुना न शर्म लभते रामः सिंहादिदैवद्विवः मारुतो देवी शोकेन मा भूते मनसो प्रियं सजीवपत्या शक्रेण भर्त्रा नाथवदीह्यसि रामात् विशिष्टकोऽन्योऽस्ति कश्चित् सौमित्रिणा समः अग्निमारुतकल्पौदो भ्रातरो तव संशयो नास्मिं स्थिरं वत्ससि देवि देशे रक्षोगणैरध्युषिते अधिरुद्रौद्रे न ते चिरादागमनं प्रियस्य क्षमस्वमल्सङ्गमकालमात्रम्। इति श्रीमद्रामायणे सुन्दरकाण्डे 1940 सर्गः। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। सर्वं श्रीकृष्णार्पणमस्तु।